श्रीरङ्गनाथ मङ्गलाशासनम्। श्रीनिवासयतीन्द्रादीन् गुरून्नत्वा महात्मनः तत्कृपापरतन्त्रोऽहम् कुर्वे यत्नम् हरेस्तुतौ। श्रीरङ्गे राजते योऽसौ श्रीरङ्गे यश्च जायते तस्य श्रीरङ्गनाथस्य स्तवम् कुर्वे यथामति। श्रीहस्तलालनानन्दी मृदुपादसरोरुहे सर्वोत्तुङ्गाय नित्यम् स्यात् श्रीरङ्गेशाय मङ्गलम्। श्रीनिवासयतीशान गुरुवर्यमवेक्ष्य मे सर्वापराधान् क्षन्त्रे स्यात् श्रीरङ्गेशाय मङ्गलम्। श्रीमत्कौस्तुभरत्नाभा भासुरायासुरारये भूयात् श्रीवत्सवक्षाय श्रीरङ्गेशाय मङ्गलम्। श्रीरङ्गस्थलवास्तव्य भव्यभाग्यफलात्मने आत्मने सर्वतो भूयात् श्रीरङ्गेशाय मङ्गलम्। श्रीमद्वेङ्कटनाथार्य स्तुतिप्रीतहृदे निशम् निशीशाय सदा भूयात् श्रीरङ्गेशाय मङ्गलम्। श्रीमदिक्ष्वाकुवंश्यानाम् कुलार्थाय महात्मनाम् सर्वदायार्थिनाम् भूयात् श्रीरङ्गेशाय मङ्गलम्। श्रीमते निगमान्तैकवेद्याय शेषशेषिणे प्राप्याय प्रापकाय स्यात् श्रीरङ्गेशाय मङ्गलम्। श्रीपराङ्कुशयोगीन्द्र पदपद्मनिषेवणात् लब्धात्मना मया कारि श्रीरङ्गेश्वर मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् श्रीरङ्गेश्वर मङ्गलम्। ये पठन्ति महात्मानस्ते